से मावर्धन्तु वामगिरः युम् नैर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे व्यानश्च मे असुश्च मे चित्तम् च महाधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च मा ओजश्च मे सहश्च मा आयुश्च मे जरा च मा आत्मा च मे धनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे अस्थानि च मे परोघुंषि च मे शरीराणि च मे ज्येष्ठ्यम् च मा आधिपत्यम् च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृत्तम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे कृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुपथं च मा वृत्तं च मरुद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे सुश्च मे प्रसूश्च मे सीरं च मे लयश्च मरुतं च मे व्रतं च मे अयक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुखं च मे शयनं च मे सोषा च मे सुदिदं च मे मधुच मे सक्तिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे चैत्रं च मा औतिथ्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कूयवाच मे अन्नं च मे अक्षुश्च मे व्रीहयश्च मे यवाश्च मे आशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्पाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अलवश्च मे श्यामाकाश्च मे निवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे गताश्च मे वनस्पतयश्च मे हिरण्यं च मे अयश्च मे सीसं च मे ऋपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मा आपश्च मे विरुदश्च मा ओषधयश्च मे कृष्टपच्यं च मे अकृष्टपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे पशु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मा एमश्च मा इतिश्च मे गतिश्च मे अग्निश्च मा इन्द्रश्च मे सोमश्च मा इन्द्रश्च मे
मे सविता च महिंद्रश्च मे सरस्वती च महिंद्रश्च मे पूषा च महिंद्रश्च मे बृहस्पतिश्च महिंद्रश्च मे मित्रश्च महिंद्रश्च मे वरुणश्च महिंद्रश्च मे त्वष्टा च महिंद्रश्च मे दाता च महिंद्रश्च मे विष्णुश्च महिंद्रश्च मे अश्विनौ च महिंद्रश्च मे मरुतश्च महिंद्रश्च मे विश्वे च मे देवा इंद्रश्च मे पृथ्वी च महिंद्रश्च मे अंतरिक्षम च महिंद्रश्च मे यौ च महिंद्रश्च मे दिशश्च महिंद्रश्च मे मूर्धा च महिंद्रश्च मे प्रजापतिश्च महिंद्रश्च मे अगुंशुश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे अधिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे महेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे औष्णश्च मे पत्नीवतश्च मे हरियोजनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णीयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरवाच्च मे दिशवने च मे द्रोणकलशश्च मे वायव्यानि च मे ऊतभृच्च म आघवनीयश्च म आग्नेहीद्रं च मे हविर्गानं च मे गृहश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अभृतश्च मे स्वागाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दितिश्च मे द्यौश्च मे शक्परिरङ्गुलयोगिशश्च मे यज्ञेन कल्पन्ता ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे होरात्रयोः वृष्ट्या बृहद्रतत्तरे च मे यज्ञेन कल्पिता वाच्च मे दित्यौ हि च मे पञ्चवाच्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौ हि च मे अष्टवाच्च मे पष्टौ हि च म उक्षा च मे वशा च म वृषभश्च मे देहश्च मे अनड्वाच्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुश्च मे अष्टौ च मे द्वादश च मे षोडश च मे द्विगुंशतिश्च मे चतुर्विगुंशतिश्च मे अष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षड्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नियश्चाध्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च देवहुर्मनुर्यज्ञ निर्बृहस्पतिरुक्ता
वदानि शगुं से षद्विश्वे देवाः सूक्तवाच पृथिवीमा धर्मा माहिगुंसिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाच मुद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु शान्ति शान्ति शान्तिः।